अतः तृतीयोऽध्यायः हरिः ॐ मः आशु शिशानो मृगभो न भीमो घनाघनः क्षोभनशर्कनीनां सङ्क्रन्दनो निमिक एकवीरः शतघ्नसेना अजयत् साकमिन्द्रः सङ्क्रन्दनेनानिमिषेण जिह्नुना जुत्कारेण दुश्चेवनेन दृष्टुना तदिन्द्रेण जयत तत्सहध्वं जुदो नर इकुहस्तेन वृक्ना स इकुहस्तैः सनिखङ्गि शेषगुसृष्टा सयुध इन्द्रो गणेन सगुसृष्टजित्सोमपा बाहुश्रद्धयुग्रधन्वा प्रतिहिता विरस्ता बृहस्पते परिधिया रथेन रक्षोहा मित्रा अपवादमानः प्रभञ्जत्सेनाः प्रवीणो जुदा जयन्स्माकमेद्य वितारतानाम् बलविज्ञायस्तवीरः प्रवीरः सहस्वन्वाजी सहमान उग्रः अभिवीरो अभिसत्वा सहोजा जयद्रमिन्दरतमा तिष्ठ गोत्रमिदं गोविदं वज्रबाहुञ्जयन्तमस्म प्रमिनन्तमोजसा इमगुंसजाता अनुवीरयद्वग्मिन्द्रगुंसकायो अनुसगुरवद्दम् अभिगोत्राणि सहसा गाहमानो दयो वीरः शतमन्युरिन्द्रः दुश्चेवनः पृतनाखाडयुधोऽस्माकगुंसेना अवतु प्रयोत्सु इन्द्रासानेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां ऋतो यत्वग्रम् इन्द्रस्य विघ्नो वरुणस्य राज्ञ आदित्यानां मरुताग्निशर्द उग्रम् महामनसां भुवनस्य बाणाङ्गोखो देवानां जयतामुदस्तात् उदरकयमघवन्नाद्युधानि सत्त्वानां मामकानां मनाघोषे उद्वित्रहन्नाजिनां वाजिनान्यद्रथानां जयन्तां जन्तुकोकाः अस्माकमिन्द्रकासंवृते क्षुद्धो जे कोऽस्माकं ज्या इकवस्ता जयन्तु अस्माकं वीरा उतरे भवन्तु स्मा उदेवा अवतावेकु अमीखाञ्चित्तं प्रतिधोपयन्ति गृहाणाङ्गन्यप्वै परेहि अभिप्रेहि निर्दहरिशोकैरन्धेना मित्रास्तमसा सतन्ताम् अवशिष्टा परापतशरभ्य ब्रह्मसगुंसिते गच्छामित्रान् प्रपद्य सोमामिखाङ्कञ्चनोच्छिकः प्रेता जयता नर इन्द्रो वः शर्म जत्सतु उग्रा वः सन्तु बाहवो नादृक्षा जता सतः असौ जासेना मरुतः परेखामभ्येति न ओजसा स्वर्धमाना तङ्गुहत तमसापभ्रतेन जथामि अन्यो अन्यन्न जानन्न जत्रवानाः सम्पतन्ति कुमाराभिषिका इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म जच्छतु विश्वा शर्म जच्छतु शर्मर्माणि ते बर्वना छादयामि सोमस्पा राजा मृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तं त्वानु देवा मदन्तु तत्सद्रुद्रे तृतीयोऽध्यायः नमः संभवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः नमः पार्वतीपतय हर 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 महादेव शम्भो।